सो अन्वाख्येयाः ये शब्दाः ये चापि प्रतिपादकाः अहं प्रथमं शब्दं स्वीकृतवान् कारण तत्र पूर्वोक्तम् अपोद्धारपदार्थाये ये चार्थाः स्थितलक्षणाः इति तत्र अर्थविषये प्रतिपादयति तर्हि वयम् अस्माकम् एकः क्रमः शब्दः अर्थः सम्बन्धः तदनन्तरं पुनः प्रयोजनम् इति एकः क्रमशः अहं स्वीकृतवान् तेन कारणेन अहम् एतेन आरम्भं कृतवान् विवरणस्य साध्वसाधुषु शब्देषु साधुषु साध्वसाधुषु शब्देषु शब्दार्थ संबंधेषु इति तत्र साधु शब्दः अर्थः संबंधः एवं असाधु शब्दः अर्थः तस्य संबंधः तर्हि एवं भिन्न भिन्न शब्दाः भवन्ति तेषु ये अन्वाख्येयाः तदनन्तरं पुनः ये च प्रतिपादकाः इति द्वयम् अभवत् इति एवं शब्दाः सन्ति इति अर्थः च सन्ति इति अन्वयं करणीयम् अस्माभिः साध्वसाधुषु शब्देषु ये अन्वख्येयाः ये च प्रतिपादकाः शब्दाः च सन्ति इति प्रतिपादकाः शब्दाः च सन्ति इति अस्माभिः अध्याहर्तव्यं तद् वस्तुतः तत्र नास्ति अस्माभिः स्वीकरणीयम् पूर्ण अर्थावगमनाय तर्हि साधुषु शब्देषु किं किम् अस्ति अन्वाख्येयाः शब्दाः सन्ति प्रतिपादकाः अपि शब्दाः सन्ति अन्वाख्येयाः शब्दाः नाम यदा रामः पाठशालां गच्छति इत्यादि पदवाक्यरूपेण शब्दाः तत्र पदानि मिलित्वा वाक्यं भवति यदा वाक्यं भवति तर्हि पदानां सत्त्वं नश्यति वाक्यस्यैव अर्थः तिष्ठति इति अस्ति तदनन्तरं पुनः अग्रे वयं गच्छामः चेत् ये अपोद्धारपदार्थाः स्थितलक्षणाः च अर्थाः सन्ति इदानीम् अर्थाः अपि द्विविधाः के भवन्ति के अर्थाः इति तत्र एकम् उक्तम् अपोद्धारपदार्थाः इति अर्थात् पदानि यदा मिलित्वा भवन्ति तर्हि पदानि मिलित्वा भवन्ति अपोद्धारपदार्थाः इति अर्थात् तेषां किं प्रकृतिप्रत्ययार्थान् वयं विविच्य कर्तुं शक्नुमः इति प्रकृतेः अर्थः भिन्नः प्रत्ययस्य अर्थः भिन्नः इति अपोद्धारः प्रकृति प्रत्ययार्थाः इत्यर्थः अपोद्धारार्थाः इत्युक्ते किमस्ति अपोद्धारपदार्थाः इत्युक्ते तस्य आशयः किं पदं प्रकृतिः प्रत्ययश्च तत्र किमस्ति पदं नाम किमस्ति प्रकृतिः प्रत्ययश्च न पारिभाषिकमस्ति अत्र तस्य अर्थः अपोद्धाराश्च ते तत्र एवं तस्य विग्रहवाक्यमस्ति पदं पद्यते बोध्यते तस्य विग्रहवाक्यं वदामि पद्यते पद्यते इत्यस्य कः अर्थः बोध्यते इति पदं पदशब्दस्य एवम् अर्थः अस्ति पद्यते पद्यते इत्युक्ते बोध्यते किं बोध्यते अर्थः अनेन इति पदं पदस्य एवमस्ति विवरणं पदं नाम किं पदं नाम पद्यते अथवा बोध्यते अनेन इति पदं किं पद्यते बोध्यते किम् अर्थः बोध्यते अर्थः अनेन इति पदं प्रकृतिः प्रत्ययश्च न पारिभाषिकं तत् प्रकृतिः प्रत्ययश्च तस्य अर्थाः अपोद्धाराः ते पदार्थाः अपोद्धाराः इत्यस्य विवरणमपि वदामि इदानीं पदार्थः इति उक्तम् अस्माभिः पदं नाम पद्यते बोध्यते अर्थः अनेन इति पदं तदनन्तरं पुनः पदार्थाद् अपोध्रियन्ते पदार्थाद्
अपोध्रियन्ते अपोध्रियन्ते इत्युक्ते विभज्यन्ते इत्यर्थः पदार्थात् पदार्थात् अपोध्रियन्ते अपोध्रियन्ते अथवा विभज्यन्ते इति अपोद्धाराः पदार्थात् अपोध्रियन्ते विभज्यन्ते पदार्थात् तर्हि पद्यते बोध्यते अर्थः अनेन इति पदम् तदनन्तरं तस्य पदस्य अर्थः अपोद्धारपदार्थाः तस्य अर्थः अपोद्धाराश्च ते पदार्थाः अपोद्धारपदार्थाः इति इत्युक्ते तस्य सामान्यरूपेण सरलया भाषया अर्थं वदामः चेत् किं वदामः तत्र प्रकृतिप्रत्ययार्थाः इत्यर्थः प्रकृतिप्रत्ययार्थाः प्रकृतेः प्रत्ययस्य च अर्थाः अपोद्धारपदार्थाः इत्युच्यते कारणं तत्र किमस्ति प्रकृति अनन्तरं प्रत्ययः एतौ द्वौ मिलित्वा तत्र भवतः तर्हि तं विभज्य तस्य अर्थं वयम् अवगन्तुं शक्नुमः तं विभज्य प्रकृति भिन्नं प्रत्ययः भिन्नः अनन्तरं प्रकृतेः अर्थः प्रत्ययस्य अर्थः इति भिन्नं भिन्नं तदेव वस्तुतः अपोद्धारपदार्थः इति उच्यते एकं पदं तस्मिन् पदे प्रकृतिः तस्मिन् पदे प्रत्ययः तद् मिलित्वा भवति प्रकृतिप्रत्ययः इति तद् वयं पूर्वम् उक्तवन्तः प्रतिपादकाः इति प्रकृतिप्रत्ययः तर्हि तस्य प्रकृतेः अर्थः अनन्तरं प्रत्ययस्य अर्थः अर्थात् अपोद्धारपदार्थ इत्युक्ते पदस्य प्रकृतेः प्रत्ययस्य च अर्थाः इत्यर्थः तदनन्तरं पुनः अर्थः स्थितलक्षणाः इति अग्रिमम् स्थितलक्षणाः नाम किमस्ति स्थितलक्षणाः नाम तत् किञ्चित् भिन्नम् अर्थात् यस्य नाशः एव न भवति स्थितलक्षणाः भवन्ति अर्थात् वाक्यार्थरूपः अर्थः किमस्ति इति वदामि यदा वयं शब्दानां पदानाम् उच्चारणं कुर्मः तत्र प्रथमं वर्णाः भवन्ति तदनन्तरं पदानि भवन्ति पदं नाम प्रकृतिप्रत्ययाः भवन्ति तर्हि तस्य प्रकृतिप्रत्ययार्थम् एतत् सर्वं भवति परन्तु यदा वयम् एकवारम् उच्चारणं कुर्मः तर्हि तस्य कश्चन अर्थबोधः भवति तत्र पुनः पदमपि न भवति तत्र प्रकृतिप्रत्यय इत्यादिकमपि न भवति तदा एकवारं वाक्यं पूर्णरूपेण वयम् उच्चारणं कुर्मः तर्हि तत्र किं भवति वाक्यार्थज्ञानं भवति तर्हि वाक्यार्थज्ञानस्य उपायः भवति पदानाम् अर्थबोधः ते स्थितलक्षणाः भवन्ति स्थितलक्षणाः इति तेषां कदापि नाशः न भवति अर्थात् कदापि नष्टं न भवति अर्थात् स्थितलक्षणाः भवन्ति ते सर्वदा तेषां स्वभावः तादृशः भवति ते वस्तुतः किं भवति वाक्यार्थः तिष्ठति पदार्थः न अर्थात् पदानि मिलित्वा वाक्यार्थः भवति एकवारं वाक्यं भवति वाक्यार्थबोधः भवति पुनः पदानि न भवन्ति अर्थात् स्थितलक्षणाः नाम एकया दृष्ट्या वाक्यार्थः स्थितलक्षणाः नाम वाक्यार्थः किमर्थं स्थितलक्षणाः इति उच्यन्ते वाक्यार्थस्य कारणं वयं जानीमः वर्णाः मिलित्वा पदानि भवन्ति पदानि मिलित्वा वाक्यं भवति एकवारं वाक्यं वाक्यार्थं बोधयित्वा पदानि पुनः तत्र कोऽपि तत्र सम्बन्धः नास्ति अथवा व्यावहारिकत्वं नास्ति वाक्यार्थबोधे सति पदानां कार्यं समाप्तं पुनः वाक्यार्थः तिष्ठति तद् स्थिरं तिष्ठति तस्य कदापि भेदः न भवति तदेव तत्र इत्युक्ते वाक्यार्थं बोधयित्वा पदार्थाः अप्रत्यक्षाः भवन्ति ते विरहिताः भवन्ति तेषां कार्यं समाप्तं तेषां ते
तत् कार्यं समाप्य ते चरितार्थाः भवन्ति तत्र वाक्यार्थ तेन कारणेन वयं वदामः व्याकरणे वाक्यस्फोटः एव अत्यन्तं महत्त्वपूर्णः तदेव परमं सत्यमिति कारणम् एकवारं वयं सामान्यव्यवहारेपि वयं पश्यामः यदा वयं वाक्यार्थस्य अवबोधः अस्माकं भवति तदनन्तरं वयं पदानां पुनः चिन्तनं न कुर्मः न अहं कार्यालयं गच्छामि गच्छामि पर्यन्तं भवति तावत् पर्यन्तं जिज्ञासा भवति तदा एकवारं क्रियापदस्यापि अन्तिमवर्णस्य उच्चारणं यदा भवति तदा पुनः अस्माकं पदेषु रुचिः न भवति वाक्यार्थः ज्ञातः तावत् पर्यन्तं भवन्तः चिन्तयन्ति रामः ओ रामः पाठशालां द्वितीया रैट् गच्छ गच्छ अग्रे ति गच्छति इत्युक्ते गच्छति इति यावत् पर्यन्तम् उच्चारणं भवति तदा तस्य अनन्तरक्षणे किं भवति वाक्यार्थबोधः भवति तावत् पर्यन्तं न भवति अन्तिमक्षणपर्यन्तं किं भवति तत्र जिज्ञासा भवति अन्तिमस्वरस्यापि यदा उच्चारणं वयं शृणुमः तदा एतानि पदानि चरितार्थानि भवन्ति तेषां कार्यं समाप्तं पुनः वयमपि तत्र न चिन्तयामः तर्हि अस्माकं पुनः किं जातं तत्र वाक्यार्थबोधः जातः तद् वस्तुतः शाश्वतं तद् नित्यं भवति तदा अन्येषां सर्वेषामपि कार्यं तत्र समाप्तं भवति तावत् पर्यन्तं तदर्थं तेन कारणेन वाक्यार्थाः स्थितलक्षणाः इत्युच्यन्ते तर्हि अबोधारपदार्थाः ये च स्थितलक्षणाः अर्थाः च सन्ति इत्यर्थः अर्थात् द्विविधाः अर्थः किं भवति तत्र एकं तु अबोधारपदार्थाः अर्थात् प्रकृतिप्रत्ययोः अर्थाः अपरं तु किमस्ति स्थितलक्षणाः अर्थाः वाक्यस्य अर्थः इति सरलया भाषा वाक्यस्य अर्थः एवम् अर्थद्वैविध्यं प्रकृतिप्रत्ययार्थाः इति अबोधारपदार्थाः अर्थात् विभज्य पदार्थाद् विभज्यन्ते इति अर्थात् विभज्य तत्र अर्थस्य बोधनं करोति इति विभज्यन्ते इति अबोधाराः पद्यते बोध्यते अर्थाः अनेन इति पदं प्रकृतिः प्रत्ययश्च पदं नाम प्रकृतिः प्रत्ययश्च तस्य अर्थाः अबोधाराः च ते पदार्थाः ते अबोधारपदार्थाः इति प्रकृति प्रत्ययार्थाः स्थितलक्षणाः नाम वाक्यार्थाः इति एतावत् उक्त्वा इदानीम् एतयोः द्वयोः सम्बन्धः तत्रापि प्रथमं किमस्ति तत्र कार्यकारणभावेन इति एकविधः सम्बन्धः कार्यकारणभावः नाम किमस्ति तत्पूर्वं मया उक्तं शब्दस्य अर्थस्य च कश्चन कार्यकारणभावः भवति तद् कथं भवति इत्युक्ते यः शब्दस्य प्रयोगं करोति तस्य कृते यः शब्दस्य प्रयोगं करोति तस्य कृते शब्दप्रयोगः किमर्थं शब्दप्रयोगः करणीयः भवति शब्दः इति अस्माकं स्फोटः इति शब्दः नास्ति रामः कृष्णः इत्यादि शब्दः यदा गौ इत्यादि शब्दाः तर्हि तस्य शब्दस्य प्रयोगे किं भवति अर्थः कारणं भवति शब्दस्य प्रयोगाय किं भवति अर्थः कारणं भवति भवतां हस्ते एका लेखनी अस्ति अर्थः तस्य कृते एकस्य शब्दस्य प्रयोगः भवति सत्यं खलु तर्हि यः शब्दस्य प्रयोगं प्रथमं करोति तस्य कृते शब्दः कार्यम् अर्थः कारणं कारण कस्मिन्नपि अर्थम् उद्दिश्य शब्दस्य प्रयोगं करोति तर्हि अर्थः कारणं शब्दः कार्यम् अपरं तु यः कोऽपि वा शब्दं श्रुत्वा तस्य अर्थम् अवगच्छति तत्र तु शब्दः कारणम् अर्थः कार्यम्
कारण तत्र ग्रहणं भवति। शब्दं श्रुत्वा अर्थस्य ग्रहणं करोति, तस्य कृते अर्थग्रहणाय शब्दः कारणं, शब्दः कारणं चेत् अर्थः कार्यम्। तर्हि उभयविधं यः शब्दस्य प्रयोगं करोति, यः शब्दस्य श्रवणं करोति, एतदनुसारं तत्र कार्यकारणभेदः भवति। कार्यकारणे भेदः, कार्यकारणयोः भेदः भवति। परन्तु अयं सम्बन्धः अस्ति, कार्यकारणसम्बन्धः अस्ति। शब्दस्य अर्थस्य च कार्यकारणसम्बन्धः। यः प्रथमं शब्दस्य प्रयोगं करोति, तस्य कृते शब्दः कार्यम्, अर्थः कारणम्। यः शब्दं श्रुत्वा अर्थम् अवगच्छति, तस्य कृते शब्दः कारणम्, अर्थः कार्यम् इति भेदः। तर्हि शब्दस्य अर्थस्य च मध्ये, तयोः मध्ये कार्यकारणरूपम् अस्ति। एवं पश्यामः चेत् यथा शब्दस्य निमित्तम् अर्थः भवति, अर्थस्य निमित्तं शब्दोऽपि भवति, उभयतापि भवति। शब्दस्य निमित्तम् अर्थः भवति, अर्थस्य निमित्तं शब्दः अपि भवति। तर्हि शब्दः अर्थस्य कृते प्रयुज्यते, अर्थस्य अवगमनाय शब्दस्य प्रयोगं करोति इति उभयतापि भवति। तर्हि एवम् एतयोः सम्बन्धः कथं भवति? कार्यकारणभावेन इति एकः प्रकारः सम्बन्धः, कार्यकारणसम्बन्धः। शब्दस्य अर्थस्य च परस्परं सम्बन्धस्य एकविधः अस्ति कार्यकारणसम्बन्धः इति। अपरः कीदृशः भवति? अपरः तु भवति किं भवति? योग्यभावः इति। योग्यभावेन च स्थिताः इति। तत्र एका योग्यतापि अस्ति एतयोः द्वयोः मध्ये। अर्थात् शब्दानाम् अर्थबोधनाय किं भवति? एकम् अर्थम् अवगमयितुं किञ्चित् शक्तिः भवति। तदेव तत्र योग्यता इति, तादात्म्यम् इति भवति। तादात्म्यम् इति भवति, तादात्म्यम् इत्युच्यते। अर्थात् यदा वयं जानीमः, यदा एकैक इन्द्रियस्य एकैकं ज्ञानं प्राप्तुं शक्नोति। यदा जिह्वा अस्ति, तद् रुचिम् अवगन्तुं शक्नोति। अनन्तरं यदा चक्षुः भवति, तद् किमपि द्रष्टुं शक्नोति। तस्य योग्यता अस्ति, अर्थात् नेत्रस्य योग्यता अस्ति तद् द्रष्टुं शक्नोति इति, अथवा रुचिम् अवगन्तुं शक्नोति इति तस्य योग्यता भवति। कस्य योग्यता भवति? जिह्वायाः योग्यता भवति। एवं तत्र शब्दविशेषैः अर्थानां विशेषणं बोधयितुं काचित् योग्यता भवति। तद् वस्तुतः यदा इन्द्रियाणां विषयाणां च परस्परसम्बन्धः भवति, तदर्थं काचित् योग्यता अस्ति। एवमेवं शब्दानाम् अर्थानां च परस्परं काचित् योग्यतारूपसम्बन्धः अस्ति। कारणम् अर्थस्य अवगमनाय, अर्थबोधनाय शब्दाः एव भवन्ति। तद्विहाय न कर्तुं शक्नोति। यदा वयं वदामः, यदा द्रष्टुं चक्षुरिन्द्रियमेव आवश्यकम्, तद्विना अन्यस्य इन्द्रियस्य योग्यता नास्ति तत् कर्तुं। श्रवणाय श्रोत्रेन्द्रियमेव आवश्यकम्, अन्यस्य श्रोत्रेन्द्रियेण द्रष्टुं वा चक्षुरिन्द्रियेण श्रोतुं वा वयं न शक्नुमः। तस्य कारणं नाम तत्र इन्द्रियविषययोः परस्परयोग्यता इति कश्चन विषयः अस्ति। एवमेव शब्दस्य अर्थस्य च शब्दानाम् अर्थानां च एवमेव परस्परं काचित् योग्यता अस्ति। तया योग्यतया एतद् अवगन्तुं वयं शक्नुमः, अन्यथा न भवति। तर्हि एषः कश्चन अपरः सम्बन्धः योग्यभावेन च स्थिताः इति। योग्यभावेन च स्थिताः इति। तर्हि योग्यतारूपं कश्चन सम्बन्धः अपि
तत्र अस्ति इति आशयः। तर्हि पश्यतु पुनरेकवारं तत्र के विषयाः आगताः। साध्वसाधुषु शब्देषु ये अन्वाख्येयाः शब्दाः, ये च प्रतिपादकाः शब्दाः च सन्ति, ये अपोद्धारपदार्थाः स्थितलक्षणाः च अर्थाः सन्ति, ये कार्यकारणभावेन योग्यभावेन च स्थिताः सम्बन्धाः अपि सन्ति। तर्हि इदानीं वयं शब्दयोः विषये उक्तम्, अर्थयोः विषये उक्तं, तयोः सम्बन्धविषये अपि उक्तं। तत्र कार्यकारणसम्बन्धः अनन्तरं योग्यतासम्बन्धः इति द्विधा तत्र सम्बन्धः अपि उक्तम्। इदानीं प्रयोजनद्वयम् अस्माभिः प्रतिपादनीयमस्ति। तत् प्रयोजनद्वयं वयम् अग्रिमवर्गे वयं कुर्मः। इदानीं वयम् अत्र तिष्ठामः। अबोद्धारपदार्था ये चार्थाः स्थितलक्षणाः, अन्वाख्येयाश्च ये शब्दाः, ये चापि प्रतिपादकाः कार्यकारणभावेन योग्यभावेन च स्थिताः धर्मे च प्रत्यये चाङ्गं सम्बन्धः साध्वसाधुषु इति कारिकाद्वये वयं तिष्ठामः। अग्रिमकारिका वयम् अग्रिमबुधवासरस्य वर्गे वयं चर्चां कुर्मः।